कस्मिंश्चित् नगरे चन्द्रो नाम भूपतिः प्रतिवसति स्म। तस्य पुत्राः वानरक्रीडारताः वानरयूथं नित्यमेव विविधैः भोज्यपदार्थैः पुष्टिं नयन्ति स्म। तस्मिन् राजगृहे बालवाहनयोग्यं मेषयूथमासीत्। तेषां मेषाणां मध्ये एको मेषः वानरक्रीडारताः अहर्निशं महानसं प्रविश्य यत् पश्यति तद् भक्षयति। ते च सूपकाराः यत्किञ्चित् काष्ठं मृण्मयं भाजनं कांस्यताम्रपात्रं वा पश्यन्ति तेन तम् आशु ताडयन्ति स्म। मेषस्य सूपकाराणां च कलहम् अवेक्ष्य नीतिविदाम् अग्रणीः वानरयूथपतिः अचिन्तयत्, एतेषां कलहो न वानराणां हिताय। एवं विचार्य स यूथपः सर्वान् कपीन् आहूय रहसि अवदत्, सूपकाराणां मेषेण सह एषः कलहः नूनं भवतां विनाशकारणं भविष्यति। उक्तं हि तस्मात् स्यात् कलहो यत्र गृहे नित्यमकारणः तद्गृहं जीवितं वाञ्छन् दूरतः परिवर्जयेत्। ततः सर्वेषां संक्षयो न भवेत्। तदेतद् राजभवनं परित्यज्य वनं गच्छामः। यतः कलहान्तानि हर्म्याणि कुवाक्यान्तं सौहृदं कुराजान्तानि राष्ट्राणि कुकर्मान्तं यशो नृणाम्। तस्य वचनम् अश्रद्धेयं मत्वा मदोद्धताः कपयः प्रहस्य अवदन्, भो किमिदमुच्यते? न वयं स्वर्गसमान उपभोगान् विहाय अटव्यां क्षारतिक्तकषायकटुरूक्षफलानि भक्षिष्यामः। तच्छ्रुत्वा शाश्रुनयनः यूथपतिः सगद्गदम् उक्तवान्, रसनास्वादलुब्धाः यूयम् अस्य सुखस्य कुपरिणामं न जानीथ। अहं तु वनं गच्छामि। अध अन्यस्मिन् अहनि स मेषो यावद् महानसं प्रविशति तावद् सूपकारेण अर्धज्वलितकाष्ठेन ताडितः। ऊर्णाप्रचुरः मेषः वह्निना जाज्वल्यमानशरीरः निकटस्थाम् अश्वशालां प्रविशति दाहवेदनया च भूमौ लुटति। तस्य क्षितौ प्रलुटतः तृणेषु वह्निज्वालाः समुद्धिताः। ज्वालमालाकुलाः अश्वाः प्राणत्राणाय इतस्ततः अधावन्। तेषु केचित् दग्धाः, केचित् अर्धदग्धाः, केचन च पञ्चत्वं गताः। दग्धां हयशालां विज्ञाय स विषादः राजा शालिहोत्रज्ञान् वैद्यान् आहूय अपृच्छत्, हा दग्धाः मे घोटकाः, कथं रक्षणीयाः? सपदि उपायः क्रियताम्। तदा वैद्यः प्रोवाच, कपीनां मेधसा दोषो वह्निदाहसमुद्भवः अश्वानां नाशमभ्येदि तमः सूर्योदये यथा। यथोचितं क्रियताम् इति राजादेशं श्रुत्वा सर्वे भयत्रस्ताः कपयः अचिन्तयन्, हा हताः वयम्, अवधीरिताः अस्माभिः गुरुजनोपदेशाः। उक्तं हि मित्ररूपाः हि रिपवः सम्भाष्यन्ते विचक्षणैः, ये हितं वाक्यमुत्सृज्य विपरीतोपसेविनः।